नमस्कार। मम गटस्य नाम सम्मोहन अस्त्र। गट क्रमांक 2 एकपात्री अभिनय स्पर्धा। सुप्रभात छात्रः, यूयं किं कथा श्रोतुम् इच्छत? एवमस्तु, अद्य अहं रामायणस्य कथा कथयामि। एके दिने रामः लक्ष्मणेन सह बभाषे। अनन्तरं लक्ष्मणः जगाम। अन्यस्मात् पार्श्वात् सीता आगतवान्। सीता उवाच, आर्यपुत्र, अत्र अस्ति भवान्? तदा रामः उवाच, आं सीते, भवतु कुत्र गता आसीत्? सीता उवाच, श्वश्रूजनानां पादाभिवन्दनं कर्तुं गता आसम्। तत्समाप्य भवन्तमेव अन्विष्यन्ति आगता अहम्। एवम्? आम् आर्यपुत्र, वनगमनाय त्वरते मम हृदयम्। तदा रामः उवाच, वनगमनक्लेशं कथं जानीयति अहं शीर्षमृद्वी? तत् किमर्थम्? सीता उवाच, बहुजनसङ्कुलिते अस्मिन् अयोध्या राजभवने दिने सकृत्। आर्यपुत्रस्य मुखदर्शनमपि दुःशकमेव। विविक्ते अरण्ये तु निर्बाधं तत् कर्तुं शक्यमिति। अहो मुग्धता अस्याः। भवतु सीते, वनगमनात् पूर्वम् अवश्यं करणीय किञ्चित् कार्यमस्ति। किं तत्? अर्थिभ्यः भूरिदानं करणीयमस्ति। के अर्थिनः? किं वा दातव्यम्? ये केऽपि अर्थिनः यत्किञ्चित् याचन्ति चेदपि अथवा न याचन्ति चेदपि अस्माभिः एव आहूय दातव्यम्। यतः क्षत्रियाणां धर्मः सः। छात्राः, कथा समाप्ता। यूयं कथस्य तात्पर्यं ज्ञात्वा लिखन्तः च। धन्यवाद। कंटेंजेंट नेम सूर्यास्त्र गट द्वितीयः। नमांसि लवस्य कुशस्य वा उक्तिरेषाः। को वा अयं कोलाहलः? राज्यज्ञैव सुखमनुभूयमानाः एते प्रजाजनः अवश्यमेव भूषणस्य प्रभु श्रीरामचन्द्रस्य कृपा प्राप्ताः। पश्य लव, कथं विराट रूपमस्य राजभवनस्य। आश्चर्य अनुभूयते केनचिदपि न वा? अस्तु, प्राप्तवन्तौ आवां राजभवनम्। मर्यादा पुरुषोत्तम प्रभु श्री रामचन्द्रस्य चरणयोः आवाभ्योः भावो प्रणामः। रामो राजमणि सदा विजयते, रामं रमेशं भजे। रामेणाभिहता निशाचरचमु, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे, भो राम मामुद्वरः। प्राज्ञां मुखे वर्तमानं सुखं, सन्तुष्टानि मनासि च। राज्ञा विषयाणि प्रीतिवक्तुं वापि असमर्थो नास्ति। विराजन्ते प्रभु श्रीरामचन्द्राः, एतेषु नमस्तुभ्यम्। अत्र आगतौ आवां गीतरामायणस्य गायनम्। अस्मिन् च गीते अयोध्यानगर्याः प्रभु श्रीरामचन्द्रस्य जन्मतः कथा श्रावयन्ते। कथं सः बाल्यकाले सर्वान् मोदन्ते स्म। कथं
जनकाय सह नूतन जीवन प्रारब्धम्। कथं गुरु वशिष्ठ शिष्या सह विद्या समाप्ताः जाताः। तत्र च वैदेहीहरणं जटायुमरणं हनुमन्त सह मेलनं बालिः वधः रावणस्य हननं दशरथस्य वचनं सह वनं गमनं पितुः स्वर्गवासः सीतायाः मेलनम् ऋषिणा सह कार्यम् इमौ भ्रातरौ विश्वामित्रेण सह तर्कासुरं हतवन्तौ। एते वशिष्ठशिष्याभ्यां प्रभु श्री रामचन्द्रस्य परितः गणपति नत्वा सरस्वती नमस्कृत्य गुरुविः नत्वा प्रस्तुतयन्ते। शृण्वन्तु जनाः, कथं सूर्यवंशे जातः राजा जीवने किं कृतवान् तस्य कीर्तिगाथाः प्रस्तुतयन्ते। जय श्रीराम। नमो नमः। द्वितीयगणान्तर्गतः मम दलस्य नाम वासवी शक्तिः इति अस्ति। प्रस्तुति करोमि रामपञ्चायतनस्य प्रसङ्गाधारितः एकपात्राभिनयः, यस्य विषयः अस्ति रामवनगमनं भरतमिलापः च। हे आर्य, वयं कुत्र गच्छामः? हे सीते, वयं चित्रकूट इति पर्वतं प्रति गच्छामः। हे मातः, मम एका प्रार्थना अस्ति, किं भवती स्वीकारं करिष्यति? हे प्रभु, प्रार्थना नहीं, आज्ञां देहि। हे मातः, मम एषा प्रार्थना अस्ति यत् यदा भरतः माम् अन्वेष्टुम् अनेन मार्गेण आगमिष्यति तदा भवती सुकोमला भविष्यति। किं भवती केभ्यश्चित् क्षणेभ्यः स्व अञ्चलस्य एतानि कण्टकानि पाषाणानि च प्रणश्यति, मां कण्टकम् उपाकर्षत्, एषा मम चिन्ता नास्ति। परं भवती मम भरतस्य पादे आघातं मा करोतु। हे प्रभु, मां दुष्टतायै क्षमा कुरु। परं किं भरतः त्वत्तः अपि सुकुमारः अस्ति? यदि भवान् एतस्य सहनं सहजतया करोति तर्हि भरतः अपि एतत् सर्वं सहिष्यते। तव मनसि तस्य कृते एतादृशी व्याकुलता किमर्थमस्ति? नहीं मातः, एषः न मम अभिप्रायः। यदि भरतम् एतत् कण्टकम् उपाकर्षत् तर्हि तत् तस्य पादं न, अपितु तस्य हृदयं विदीर्णं करिष्यति। हृदयं विदीर्णं करिष्यति? कथं? स्वपीडया न, अपितु एतत् विचार्य यदि एतस्मिन् कण्टकयुक्ते मार्गे मम भ्राता अपि अचलत्, तथा एते शूलाः तस्य पादयोः उपाकर्षन्। हे मातः, मम भ्राता भरतः कल्पनायामपि मम पीडां सोढुं न शक्नोति। अतएव यदा सः आगमिष्यति तदा भवती कमलपुष्पदलसमं सुकोमला भविष्यति। यथा आज्ञापयति भगवान्। अहो भ्रातः, उत्तरदिशः एका विशाला सेना गजैः, अश्वैः,
अस्त्रशस्त्रैः सुसज्जिता सैनिकैः सह आगच्छति। यस्याः अग्रे अयोध्यायाः पताकं गृहीत्वा एकः सैनिकः अपि चलति। अये, एषा तु अयोध्यायाः सेना अस्ति। अहो भ्रातः, कैकेय्याः पुत्रः भरतः सेनया सह अत्र एव आगच्छति। सः अस्मान् वने एकाकी दृष्ट्वा अस्माकं वधं कर्तुम् इच्छति। येन सः निष्कण्टकं भूत्वा अयोध्यायां राज्यं करिष्यति। अहं तं दण्डयिष्यामि। मा एवं त्वं कीदृशी वार्ता करोषि? भरतः मां प्राणेभ्यः अपि प्रियः अस्ति। सः अवश्यमेव माम् अयोध्यां प्रत्यानिवर्तितुम् आगच्छत्। भरते मयि च किमपि अन्तरं नास्ति। त्वं येषां कठोराणां वचनान् प्रयोगं भरताय करोषि, ते सर्वे वास्तविकरूपेण मम कृते एव सन्ति। कस्यामपि स्थित्यां पुत्रः पितुः, भ्राता भ्रातुः च प्राणान् न हर्तुं शक्नोति। हे भ्रातः, सेनया सह पितुः श्वेतछत्रं नास्ति, अतः माम् आशङ्का अभवत्। क्षमस्व, क्षमस्व। हे आर्य, हे भरत, अपि सर्वे कुशलिनः? कुलगुरु वसिष्ठः कीदृशः अस्ति? त्वं किमर्थं तपसि समं वल्कलं धारयसि? हे भ्रातः, अस्माकं पितुः स्वर्गवासः अभवत्। मम माता यत् पापम् अकरोत् तस्य कलङ्कम् अहं धारयामि। अहं क्षमाप्रार्थी अस्मि। अहं तव शरणम् आगतः अस्मि। भवान् अयोध्यायाः राज्यस्य ग्रहणं कृत्वा मम उद्धारं करोतु। सम्पूर्णं मन्त्रिमण्डलं, सर्वाः मातरः, कुलगुरु वसिष्ठः अपि एतदेव इच्छन्ति। अहं तव अनुजः अस्मि, तव पुत्रसदृशः अस्मि। यदि भवान् मया सह न आगच्छति तर्हि अहमपि अत्रैव वसामि। यावत् भविष्यति भवत्नियमावसानं तावत् भवेयमिह ते नृपपादमूले। हे वत्स, मे शापितो न परिरक्षसि चेत् स्वराज्यम्। हन्त अनुत्तरम् अभिहितम्। भवतु, एकः समयतः ते राज्यं परिपालयामि। वत्स, कः समयः? मम हस्ते निक्षिप्तं 14 वर्षान्ते तव राज्यं प्रतिग्रहीतुम् इच्छामि। हे वत्स, एवमस्तु। आर्य, अन्यमपि एकं वरं हर्तुम् इच्छामि। वत्स, किमिच्छसि? किमहं ददामि? किमहम् अनुष्ठास्यामि? पादोपभुक्ते तव पादुके मे इति प्रयच्छ प्रणताय मूर्ध्ना। यावत् भवानीष्यति कार्यसिद्धिं तावत् भविष्यति अनयोः विधेयः। हन्त भो, सूचिरेणापि कालेन यशः किञ्चित् मया अर्जितम्। अचिरेण एव कालेन भरतेन अद्य सञ्चितम्। धन्यवादः। देवेन्द्रः अपि मां रूपस्य प्रति आसक्तः भूत्वा मां छलितवान्। प्रातःकाले यदा मम पतिः स्नानार्थं गङ्गातटे गतवान् तदा ईशः तस्य वेषं धृत्वा माम् अशुद्धं कृतवान्। एतद् दृष्ट्वा गौतम ऋषिः मह्यं शापं दत्तवान्, यतः तस्मिन् क्षणे एव अहं पाषाणस्य भवामि इति। न किमपि मम दोषः। दोषः तु इन्द्रस्य आसीत्, परं शापं तु अहं प्राप्तवती। तत्क्षणेव पति गौतम ऋषिः चरणं धृत्वा अहं याचनां करोमि, मुञ्चतु मां स्वामी, मुञ्चतु। कृपया शापात् मुक्तः कुरु स्वामी,
इति निवेदितवती। तदा सः मम दशा दृष्ट्वा उक्तवान्, यदा मर्यादा पुरुषोत्तमः श्रीरामः स्वयमेव अत्र आगमिष्यति तदा भगवतः चरणस्पर्शेण त्वं शापात् मुक्तः भविष्यसि। एतस्मिन् समये एव केवलं प्रतीक्षां करोमि, कदा मम दैवतः प्रभु रामः आगमिष्यति। अत्यन्तं पीडादायकः एषः समयः एतत् जीवने। न कः अपि मम सहायकः। सदैव मनसि एव एकः प्रश्नम् आगच्छति, किं कः अपि अस्ति वा एतादृशी यः पाषाणस्य परिवर्तनं कर्तुं समर्थः अस्ति, वा एतत् वदामि कः अपि मम जीवनं पुनश्च दास्यति। एतत् एव मम अन्वेषणम् अस्ति वा कः अपि यः निरर्थकजीवनं सार्थकं करिष्यति। यदा मम चित्तम् एतादृशी विचारं कृत्वा तत् एव नकारात्मक भवति, कदा एव मम प्रभु श्रीरामचन्द्र आगतवान्। स्वामित्वविषये मम उक्तवान्, शापविषये बोधितवान्। तदा प्रभु तत्क्षणेव विलम्बं न कृत्वा मह्यं परमेश्वरस्य पवित्र चरणाभ्यां स्पर्शं कृतवान्। प्रभु मम जीवनं परिवर्तितं कृत्वा प्रभुः दयाभावेन एव मम उद्धारे अभवत्। एतत् शीलायाः परिवर्तनम् अहिल्यारूपी नारी मध्ये कुरुतः। अहो किम् एतत् मम अहोभाग्यं, साक्षात् ब्रह्माण्डस्य तारणहार मम समीपे मम उद्धाराय आगतवान्। मत समीपे भगवतः पूजार्थं न पुष्पं, न चन्दनं, न प्रार्थना, न वचनं, केवल पश्चात्तापस्य अश्रु एव। हरिचरणाभ्याम् अश्रु एव समर्पयामि। मम भक्तिभावः समर्पयामि। माम् अहिल्यां राघवेन मुक्त अकरोत्, पदस्पर्शेण अहं धन्य भवत्। जय घोषेण वनिता तस्य वाणी, उपेक्षिते स्वयं भक्त रामाभिमानी। प्रभु श्रीरामः, प्रभु श्रीरामः, प्रभु श्रीरामः। राम राम जय राजा राम, राम राम जय सीता राम। राम राम जय राजा राम, राम राम जय सीता राम। राम राम जय राजा राम, राम राम जय सीता राम। अलिकास्त्रम ग्रुप 2। अहम सीता आम मर्यादा पुरुषोत्तमः प्रभु श्रीरामस्य सीता। अद्यहं भवतः सर्वान् मम मनसः भावः कथयितुम् इच्छामि, यः मया कदापि न कथितः। एतत् कथनं तु तद्विषये भवति यदा रावणः मम अपहरणं कृतवान्। प्रभु श्रीरामः मम आर्यः तु मम इच्छा पूर्णं कर्तुं विना सन्देहं मम आवतस्य लक्ष्मणस्य इच्छा विरुद्ध एकस्य सुवर्णमृगस्य पृष्ठतः वने गतवान्। किन्तु तत्तु रावणस्य मायाजालः आसीत्। वयं तु अनभिज्ञः न जानीमः तस्य दुष्टः हेतोः विषये। सहसा अहं भगवतः श्रीरामस्य आक्रोशम् अश्रुवन् चिन्तितः च अभवन्। तदा मया लक्ष्मण भ्रातुं कथितम्, भ्रातः लक्ष्मण, किं भवान् श्रुतवान् तव भ्रातुः श्रीरामस्य मम आर्यस्य आर्तस्वरः? अहं मन्ये सः विपत्यामेव स्यात्। अहं चिन्तयामि यत् सः राक्षसे एव आवृतः स्यात्। किं भवान् भगवतः तारस्वरं श्रुतवान्? आम्, अम्ब अश्रुवान्।
गच्छति? यतः अहं जानामि यत् प्रभु रामचन्द्रं कदापि कश्चनापीतिः बद्धुं न शक्नुयात्। हे मातः, भवत्याः स्वामिनं न कोऽपि सुरः, असुरः, मानवः च पराजितं कर्तुं शक्नोति। अधुनापि यः स्वरः वयम् अश्रुवं सः एव मायाजालमपि स्यात्, अतः धैर्यं धारयितुं शान्तं भवतु। परन्तु यस्यः स्वामी संकटे अस्ति, सहायतायै आगच्छति, तां भवान् धैर्यं धारयितुं कथयति? लक्ष्मण, कथय मां यत् भवान् स्वप्राणं रक्षयितुं राक्षसेभ्यः भयभीतः अस्ति, अतः न गच्छति। किं भवान् कातरः अस्ति? धिक् त्वाम्! अम्ब, भवान् धनुष्काण्डं गृहीत्वा सर्वदा स्ववीरतायाः विषये जल्पति। अधुना वीरता दर्शनाय अवसरं प्राप्त्वा त्वया तदापि मूषकमिव वृणोति? अम्ब, एतादृशं मा वदतु। अहं मम कर्तव्यं करोमि। भ्राता प्रभु रामचन्द्र मां भवत्याः रक्षायाः दायित्वं दत्त्वा गतवान्, अतः अहं भवतीम् एकाकिनी त्यक्त्वा कदापि न गच्छामि। भवान् मम रक्षायाः चिन्तां मा करोतु। यस्य कृते अहम् एतत् सर्वं जगत् विहाय अत्र वने वसितुम् आगतवती, अहं तं विना एक क्षणमपि जीवितुं न शक्नोमि। यदि तस्य जीवितं न सुरक्षितम् अस्ति, तर्हि मम जीवितेन किं प्रयोजनम्? यदि प्रभोः जीवितस्य हानिः भवेत्, तर्हि अहमपि न जीवामि। तदा मम मृत शरीरस्य रक्षां करोतु भवान्, तथा आज्ञापालनं करोतु भवतु भ्रातुः। हे मातः, अवगमनस्य यत्नं करोतु। भ्राता कदापि संकटे न आगच्छति। त्रिलोकेन कोऽपि वीरः तं पराजितं कर्तुं शक्नुवति। अहं किमपि श्रोतुं न इच्छामि। अहं केवलं मम स्वामी प्रभु रामचन्द्रस्य जीवनरक्षाम् इच्छामि। अस्तु अम्ब। अहं भवतीं निवेदयामि, यावत् पर्यन्तम् अहं भ्रातरं गृहीत्वा न आगच्छामि, तावत् पर्यन्तं भवती एतां रेखायाः लङ्घनं न करोतु। यतः अहं मम सर्वाः स्वशक्तेः उपयोगं कृत्वा एषा रेखाम् आलिखम्। यः एतस्याः रेखायाः लङ्घनं करिष्यति, सः तत्क्षणं भस्मसात् भविष्यति। अहं गच्छामि भ्रातुरक्षणार्थम्। यदि तस्मिन् दिने अहं स्वर्णमृगं नेच्छं, तदा रामायणे अद्य लङ्कायाः उल्लेखं न भवत्, तथा परिश्रमेण रचितं सेतुमपि न भवत्। केवलम् अने केवलम् अयोध्या नगरी आनन्दं च भवताम्। दुर्गत में अभवत्, मानवा दुर्गत में अभवत्। लोभस्य कारणात् एषा दुर्गत में अभवत्। अतः लोभं त्यक्त्वा सर्वदा युष्माकं समीपे यत् किञ्चित् अस्ति तस्मिन् एव सन्तोषं भजत। धन्यवाद। लक्ष्मण, तव भ्राता संकटे अस्ति। कदाचित् कश्चन पशुः वा असुरः तस्मिन् उपरि प्रातरत्। गच्छ, शीघ्रं संरक्ष।
आर्ये जगति कोऽपि सामर्थ्यः नास्ति यः भ्रातरं सङ्कटे शिक्षति। एषः भ्रातुः ध्वनिः नास्ति। भवती धैर्यवती भवतु। यस्याः पतिः सङ्कटे अस्ति सा कथं धैर्यं धार्यवती? लक्ष्मण अपि त्वं राक्षसेभ्यः बिभेति, तस्मात् न गच्छसि। त्वम् अतीव कातरः असि। अद्य वीरता प्रदर्शनस्य अवसरः आगतः चेत् पलायसे तस्मात्। भीतं मूषक बिलान् एव न निर्गच्छसि। अद्य भ्रातुः रक्षा इति तव कर्तव्यम् अस्ति, न तु भ्रातृजायाः रक्षणम्। भ्रातुः आज्ञापालनम् इति मम कर्तव्यम्। तव सुरक्षार्थम् अहम् अद्य तिष्ठामि इति तस्य आदेशः। लक्ष्मण, त्वं सदैव दृढ आग्राही एव असि, अपि तु कातरः अपि असि। भ्रातृजाये एतत् मां कथयतु। यदि भवती कथयति तर्हि अहं गच्छामि। जीवने प्रथमः भ्रातृ आज्ञा उल्लङ्घयामि। भवती अन्तः प्रविशतु। गुरुणां प्रसादरूपेण प्राप्तया शक्त्याः अत्राहम् एकां भित्तिं निर्मितवान् अस्ति। एतां भित्त्वा कोऽपि प्रवेशितुं पर्येत् चेत् भस्मीभूतं भवेत्। भवती एषा लक्ष्मणरेषा कदापि न उल्लङ्घिता। अयि वनदेवता माता सीता रक्षयेत्। नमो नमः. My contingent name is Vayavastra. भ्रातः सः आयातः एकाकी न आयातः, स सैन्यम् आयातः। अधुना इमानि पुष्पाणि त्यजतु, धनुष्यं चोद्धरतु। तस्य आगमनात् पूर्वं शस्त्रैः सह सज्ज भवतु। अद्य तं निश्चयेन हनिष्यामि। किं पृच्छति भवान्? कः आयातः? भवतः प्रियः भरतः आयातः अस्ति। सः चित्रकूटपर्यन्तं प्राप्तः अपि। वनवासिभ्यः इयं वार्ता प्राप्ता अस्ति यत् अयोध्याधीपः भरतः चतुरङ्गसेनया सह अत्र आयातः। मया अपि स्वयमेव वृक्षमारुह्य दृष्टम्। सत्यमेव, रथस्योपरि अस्माकं सूर्यपताका कम्पमाना अस्ति, तथा अश्वः
गजापि रथम् अनुसरन्तः सन्ति। सः निश्चयेन आक्रमणं कर्तुम् एव आयातः स्यात्। तेन राजपदं तु प्राप्तं, किन्तु जनमतं न प्राप्तं स्यात्। तस्य मन्त्रीषु केनचित् सूचितं स्यात् यत् अस्मिन् सिंहासने तु श्रीरामस्य एव अधिकारः अस्ति, तथा श्रीरामः प्रजाजनः अतीव प्रियः अपि अस्ति। यदा कदाचित् प्रजाजनः एव त्वया प्राप्तम् इदं राज्यं श्रीरामाय दास्यन्ति, तत् आकरणेव भरतः चतुरङ्गसेनां स्वीकृत्य आक्रमणं कर्तुम् आगतः स्यात्। तेन चिन्तितं स्यात्, अधुना वयम् अरण्यवासिनः स्मः, निःशस्त्राः स्यामः, अतः अधुना अस्मान् हत्वा राज्यप्राप्तिः सुलभा इति। किन्तु वयं न निःशस्त्राः। कस्मात् इति कथम् अपृच्छति भवान्? यदि सः कुटिलबुद्धिः नास्ति तर्हि किमर्थं सः ससैन्यम् आगच्छति? भ्रातः, भवान् तं सरलमनः मन्यते, किन्तु राज्यपदं प्राप्य तस्य बुद्धिः भ्रष्टा जाता। स्वयं देवेन्द्रः अपि विवेकं कर्तुं न शक्नोति कदाचित्। तत्र मानवस्य का कथा? अनया राज्यशक्त्या एव भरतः अन्धः जातः। सः भवन्तम् असहाय्यं मन्यते। भ्रातः, अधुना मम अवरोधः मास्तु। अहमपि क्षत्रियः भविष्यामि। भरतस्य पराजयः तु निश्चितः। तं पराजित्य एव शान्तः भविष्यामि। भगवान् शङ्करः तस्य साहाय्यार्थम् आगच्छेत् चेदपि सः अधुना मम शस्त्रात् भरतं तारयितुं न शक्ष्यति। आज्ञापयतु भवान्। कुत्र अस्ति मे रामः? हे वृक्ष, हे खग, हे गुल्मक, वद वद रे वद, कुत्र अस्ति मे रामः? हे शिले, तव इव स्थिरमतिः भवामि, अहं तु मूकमतिः जाता अधुना। हे सरोवर, शुष्के नीरे कः का सारः? गते च रामे किमभिराम? रामेण मम जीवन सर्वथा व्यापृतम्। किं किं न कृतं मत्कृते? पञ्चवट्यामपि अस्माभिः स्वर्गः अन्वेषितः। लक्ष्मणसदृशः देवा, रामसदृशः भर्ता, मम कुटीरस्य द्वौ दीपौ इव। लक्ष्मणेन तु पुत्रवत् आर्द्रिताः। कियान् आदरः आसीत् तस्य मनसि मत्कृते। एकदा अहं प्राङ्गणे वृक्षाय जलं यच्छन्ती आसम्। सुरभिपुष्पाणि चितानि अपि पूजायाः कृते। सर्वं समाहृत्य अहं कुटीरे प्रविशन्त्यां मयि एकः काञ्चनमृगः दृष्टः मया। वस्तुतः पूर्वं न कदापि एतादृशः मृगः दृष्टः। न कदापि मम मनसि एतादृशः लोभः उत्पन्नः। किन्तु असम्भवं हेम मृगस्य जन्म, ततोऽपि सीता लुलुभे मृगाय। प्रायः समापन्न विपत्तिकाले, धियोऽपि पुंसां मलिनी भवन्ति। मलिनी,
क्षमा। सः महाभीषणः लङ्केश्वरः रावणः, मलिनमनाः, मलिनबुद्धिः, मलिनकृतिः, पथि जटायुः अपि व्यापादितः अनेन मलिनवचसा। पुलस्त्य पुत्र राक्षसेष्मा कुरुष्व वल्गनं, पुलस्त्य पुत्र राक्षसेष्मा कुरुष्व वल्गनं, जानते सुरासुरा रामकीर्तिरस्म्यहं, रामकीर्तिरस्म्यहं, यत्र तत्र राघवो माभितः स दृश्यते, वामपाणिरस्य मे संस्तरे शिरस्थले, चिन्तनेऽपि पूजये सदैव तं धनुर्धरं, चिन्तनेऽपि पूजये सदैव तं धनुर्धरं, जानते सुरासुरा रामकीर्तिरस्म्यहं, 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 रामकीर्तिरस्म्यहं। हे अशोकतरो, त्वं तु शोचितुं नार्हसि, अतः अशोकः। शोकव्यथितां मां मुञ्चस्व हे राम, आयाहि, त्रायस्व, त्रायस्व। सः मां चिन्तयति अपि वा न जाने। सर्व इच्छा आकांक्षाः त्यक्त्वा सः आदिनं ध्यात्वा योगी अपि भवेत्। निर्मोही, निस्वार्थी, कथं मम निर्वेदं तं प्रति प्राप्स्यति? तव दृष्टिपथे रे मम नयनेऽनुरक्ते, विकलिताहं विरहे ते, निर्वेदं मम विदिते भुवने, निर्मोहन जानिषे, दूरस्थितः प्रिय मे, अत्र समायाहि रे। कः अस्ति अत्र? किमिच्छति? मातः मातः इति कः सम्बोधयति? वानर, त्वमत्र किं करोषि? अत्र आयातुं कोऽपि कथं न अवरोधितवान्? कस्त्वं? कुतः आयातः? किं? श्रीरामतः आगतः? मा असत्यं वद, मम प्रेम मा परीक्षस्व। दशाननस्य कामपि अन्यां युक्तिम् अहं न मान्ये। सः कदापि विजयी न भविष्यति। वद तं, धर्मः जयति न अधर्मः, सत्यं जयति न अनृतं, क्षमा जयति न क्रोधो, देवो जयति नासुरः। मम श्रीरामः आगमिष्यति सत्वरम्। किं? तदेव वक्तुं तमागतोऽसि? कथमभिजानामि? मा वञ्चनं कुरु। प्रतीक्ष्य प्रतीक्ष्य आशा शून्यं जातं मे मनः। मृतस्य मरणं न भवेत्। रघुवरेण मौनं स्वीकृतं स्यात्, अथवा मम विस्मरणं भूतं स्यात्। रघुवरस्ते मार्गमीशन्, रघुवरस्ते मार्गमीशन्, सप्तजन्मुर्हि सीता, दूरस्थितः प्रिय मे, अत्र समायाहि रे। किं दर्शयितुमिच्छसि रे वानर?
श्रेष्ठ, हे कपि मुख्य, आगच्छ आगच्छ, वद कुत्र अस्ति मे रामः, कदा आयाति, कथमस्ति सः, किमर्थम् एतावान् विलम्बः, दिने दिने तस्य विरहेण पीडिता अहम्, प्रतीक्षया शून्यहृदया अभवमन्ते। सः आगच्छति अत्र आगच्छति। दूरे शरीरे मनसा लग्ना, यत्र हि सीता तत्र हि रामो। तेनपि वानरेण लंका दग्धा इति, दानवसेना विनष्टा इति, विवस्त्रः रावणः मस्तकहीनः जातः, यद्यपि 20 भुजाः नष्टाः, सः रावणः यमलोकं प्रस्थितः। आहा, किमर्थं वदसि स्वप्नमिति। इदमेव यदि सत्यं स्यात्, हे मातः त्रिजटे, न प्राणान् धर्तुं शक्नोमि, किमपि उपायं वद येन देहत्यागं कर्तुं शक्नोमि। न खलु रावणस्य माया एषा। रामप्रशंसा गायन् एषः आविर्भवतु अत्र। श्रीरामस्य इति हनुमान् भवान्, किन्तु नरवानरयोः मेलनं कुत्र अभूत्? न एषा रावणमाया, सत्यमेव एषः रामदूतः। हे रामदूत, कथय, किं रामः मां स्मरति? किं नित्यं मां स्मरन् रामः क्षिप्रम् इहि एष्यति इति? यद्यपि त्वां मां रावणेभ्यः मुमुक्षुः, तथापि किं वदसि एतत्? भवान् पृष्ठे उपविश्य, न कोऽपि श्रेष्ठः युक्तमेतत्। यद्यपि वायुवेगेन इव तव वेगः मां मोहयति, तथापि किम् आगच्छामि? यद्यपि एवम् आचरामि, तर्हि वायुवेगेन गच्छतः ते पृष्ठात् सागरे पतेयं वा मार्गे राक्षसः मां पुनः नयेयुः। मनस्विनी मानिनी च अहम्। वनं प्रस्थितेन रामेण सह मां स्वेच्छया प्रस्थिता। सर्वराजभोगानां परित्यागः मम एव निर्णयः। यत्र तत्र पतिः अनुसृत्यम् इति मे मतम्। अतः सराक्षसं दशग्रीवां हत्वा रामः एव माम् इतः नयतु इति तस्य कर्तव्यं, तस्य सदृशं च। तथा हि रामात् अन्यस्य संसर्गं न इच्छामि। साध्वी विनयान्विता अस्मि, अपि तु पतिव्रता अस्मि। तया सदृशं हि मया धैर्येण तिष्ठेन वर्तितव्यं खलु। तस्य महात्मनः रामस्य पत्नी अस्मि। तथैव च रामः अपि। एतेनैव मम पतिव्रत्येन मनोधैर्येण च रावणः अपि अवनतः पराभूतः। न बलेन किमपि कर्तुं प्रस्तुतः। तथैव आजन्म आचरामि, कस्मिन्नपि संकटे धैर्येण तिष्ठामि। त्वं गच्छ, रामाय मम सन्देशं कथय। अचिरादेव सः आगच्छेतुं मां नेतुम्। हे पुत्र,
रामभक्तः इति त्वं ख्यातः भवेः। अजरे अमरे त्वयि रामस्य कृपा नित्यं भवेत्। भवन्तः पृच्छन्ति का अहं कथयामि। बहु समृद्धं मम जीवनं। वस्तुतः अहं न मानववंशे जाता, किन्तु पुरुषोत्तमस्य कुटुम्बस्य सहवासे भ्रूशम् उषिता। प्रथमं तावत् श्रीरामस्य अङ्गुल्यां सुखेन विराजिता। तदा सुशीला, ऋजुस्वभावा, शान्तस्वभावा सीता माता नैकवारं मयि ईर्ष्यल्युः अभवत्। किमर्थम्? अयि भोः, अहं श्रीरामस्य निकटतमा इत्यर्थम्। किन्तु सीतायाः अपहरणम् अभवत्। तस्य शोधार्थं हनुमान् प्रस्थितः। तदा हनुमता श्रीरामः प्रार्थितः, स्वामिन्, प्रयच्छ किमपि अभिज्ञानं येन अहं तव दूतः अस्मि इति सीता माता मां प्रति निश्शङ्का भवेत्। श्रीरामेण स्वहस्तात् निष्कासिता अहं तदा हनुमतः श्रेष्ठसेवकस्य हस्ते गता। अतीव मनोहरः अनुभवः सः। अशोकवने तु यदा सीतामाता मां दृष्टवती तदा तु तस्याः अवस्था शब्दातीता। मम सखी एव अभवत् सा। तस्याः म्लानं वदनं ऊर्जया प्रकाशितम्। मां वदति, उर्मिके, न उर्मिका त्वां, साक्षात् मम आर्यपुत्रः श्रीरामः एव। न खलु एताः राक्षसः मत्थरेयुः। इति उक्त्वा सीतया अहमुरीकृता। धन्या अस्मि अहं यत् श्रीरामस्य, हनुमतः, सीतामातुः च हस्तस्पर्शेन पुनीता जाता। धन्याहं श्रीरामस्पर्शेन। धन्याहं श्री हनुमता सेवकभावेन। धन्याहं सीतामातुः सहवासेन। इदानीं का अहम् इति प्रश्नस्य उत्तरं लब्धं नु? अहमस्मि श्रीरामस्य मुद्रिका। नमो नमः। I am from group 2. Contingent name सुदर्शन चक्र। राजकुमारः भरतः मातुलगृहात् अयोध्याम् आगच्छति। तत्र
दशरथस्य मृत्युं रामस्य वनवासं च सः जानाति। व्याकुलः अधुना सः किं करिष्यति? कुत्र अस्ति यमराजः? रामः शोको नाशयते धैर्यं, शोको नाशयते श्रुतं, शोको नाशयते सर्वं, नास्ति शोकसमरिपु। अस्यायाः वार्तायाः भारम् अहं वोढुं न शक्नोमि। किं कृतं त्वया मातः? किं कृतं? धी न माता, कैकेयी तिष्ठतु, शृणोतु तव एव गौरवगाथा। मातः, किमेतत् सर्वं? तुच्छस्य मुकुटस्य कृते मम भ्रातुः जीवनं नष्टं, पितुः प्राणाः हुताः। भ्राता रामः मम पिता समानः, सीता मम माता, मम प्रिय अनुजः लक्ष्मणः वनवासे 14 वर्षाणि। किमर्थं भोः, किमर्थम्? इक्ष्वाकुकुले ज्येष्ठपुत्र राजा भवति इति परंपरा खंडिता। पितरः दुःखिता भवेयुः, रघुकुलस्य मर्यादा छिन्ना। यदि मम इंद्र समानः पिता दशरथः, तस्य वज्र समानः ज्येष्ठपुत्र रामचनस्तः, तर्हि किं करिष्यामि राजपदस्य? रामस्य दासोऽस्म्यहम्। धी त्वं दुराचारिणी, पापकर्मिणी, कुलविनाशिनी, लोभिनी। कीदृशी दुर्बुद्धिः एषा? यदा रामः नास्ति तर्हि नास्ति अयोध्या, नास्ति भरतः। न तन्त्री वाद्यते वीणा, न चक्रो विद्यते रथः। न रामो अस्ति अयोध्या, न रामो अस्ति भरतः। मम पिता किं जानाति? त्वं कृष्णः अंगार एव नाशिनी। किन्तु अहं राजधर्मं जानामि। तव कामना कदापि पूर्णा न भवेत्। अहं स्वयं श्रीरामस्य समीपे गच्छामि, तम् आह्वयामि। यदा सः न आगच्छति तर्हि अहं त्वां त्यक्त्वा वनसमीपे नन्दीग्रामे वसामि। 14 वर्षाणि तदपि। त्वं तु वनं गच्छ, अग्निं प्रविश, रज्जुं बधान वा कण्ठे, इत्येव उपायः। अहं तु अधुना जीवितः तर्हि मृतः, किन्तु मम विवेकः जागृतः। आम् भ्रातः राम, आगच्छामि। धर्मस्य विजयः भविष्यति। धर्मोदर्तः प्रभवते, धर्मात् प्रभवते सुखम्। धर्मेण लभते सर्वं, धर्मसारमिदं जगत्। मम अग्रजः राम महान्, यत्र राम तत्र नास्ति पराजयः। भविष्यति रामराज्यं, रामराज्यं, रामराज्यं। धन्यवादः। अहं रघुनाथं विना अन्यपुरुषस्य चिन्तनं न करोमि। यदि एतत् सत्यमस्ति तर्हि अद्य माता पृथ्वी मह्यं स्वस्य अन्तरं स्थानं देहि। यदि अहं मनसा कर्मणा श्रीरामस्य पूजां करोमि तर्हि अद्य माता पृथ्वी मह्यं स्वस्य अन्तरं स्थानं देहि। भगवान् श्रीरामस्य विना अहं कोऽपि पुरुषस्य न जानामि। यदि एतत् वक्तव्यं सत्यम् अस्ति तर्हि माता पृथ्वी इदानीम् एव मह्यं स्थानं देहि।
जाताः। एतस्यां पृथिव्यां परीक्षां दत्वा अहं श्रान्तं जाता। भवती मां त्वया सह नीत्वा चल हे मातः, भवत्या सह नीत्वा चल। अत्र नारीं सम्मानं न दातव्यं। हे मातः, मां नीत्वा चल। हे मातः, मां नीत्वा चल। आगच्छ मां पुत्री। मातुः अन्तरं पुत्र्यार्थं सदा एव भवति। हे मातः, आवां त्यक्त्वा कुतः? अहं युवां युष्माकं पितृभ्यं हस्ते ददामि। भविष्ये पिता एव परमदेवताः आसीत्, अतः पितृसेवा परमो धर्मः आसीत्। तर्हि पितॄणां सेवा एवं कुरुताम्। हे भगवान्, भवान् जनान् सदैव सुखं यच्छ। भगवतं प्रार्थना करोमि, अयोध्यावासीजनानां दोषं विस्मृत्य प्रजानां पुत्रवत् स्नेहं कुरु। आदरणीय गुरुजनेः नमः। आदरणीय पितृभ्यः नमः। हे रघुनाथ, यदि अहम् अन्यानि जन्मानि ग्रहीष्यामि तर्हि अखिले जन्मानि भवान् एव पतिः भवेयुः, परन्तु एतादृशी स्थितिः न भवेत्। भवतः चरणौ मम प्रणामः स्वीकरोतु। चल सीते, येषां संसारं भवत्या योग्यं नास्ति। मम समयः जातः। हे भगवान्, मम मार्गे विमुञ्चयतु। हा राम, हा राम, हे रघुकुल दीपक, हे जगताम नयनाभिराम वत्स राम, हा सलक्षण सर्वगात्र वत्स लक्ष्मण, हा पतिस्थित चित्तवृत्ते जनक सुते सीते, अरे ममात्मजा तिष्ठन्तु तिष्ठन्तु सर्वे। एतत् वनगमनस्य विचारं त्यजत्। एतस्मिन् घनान्धकारे मां विहाय मां गच्छन्तु। भ्रातृस्नेहात् पितरः स्नेहमपि तावत् लक्ष्मणं द्रष्टुमिच्छामि। अयि वैदेही, सर्वविश्वविजयी सनपि साम्प्रतां यशो भुक्तः रामेण परित्यक्त्यं लक्ष्मणेनापि निन्दितां मां परित्यज्यं त्वमपि गच्छसि नु? न न असाह्योऽहम् अधुना। हे कौसल्यानंदन राम, देहि मे प्रतिवचनम्। यः सर्वजन दुःख निवारकः, यत्कृते अपरिमितं राजवय
वैभवं तृणमदेव। सह चैतन्य स्वरूपो रामः कुत्र अस्ति? रे पुत्र, वृद्ध पित्रे एकाकी विहाय त्वत्सम्बन्धितो धर्मः किमर्थाचरितः? सूर्य इव रामगतो ततः सूर्य दिवस इव लक्ष्मणेनुगतः। तदनन्तरं सूर्य दिवसावसेन यथा छाया गच्छति तथैव सीता अदृश्यम् अभवत्। रे दुष्टकाल, पुत्रो वियोगानुभुक्त्या मम अपत्यहीनं जीवनमेव वरमासीत्। किमर्थः त्वया रामः अन्यमहीपते पुत्र न कृतः? तथा तां कपटिनीं कैकेयीं वने व्याघ्रीं कस्मात् कारणात् न कृतवान्? कस्मात् कारणात् न कृतवान्? अयि कौसल्ये, सत्त्वशीलासि खलु यत् त्वयैव रामः गर्भे धृतः। परमहम् एतत् अग्निदाहमिव असाह्यं दुःखं सोढु। परिहर्तुमपि वा असमर्थोऽस्मि। सुमित्रे, त्वमपि महती भाग्यशालिन्यासि। रघुकुल श्रेष्ठ रामं छायामिव अनुच्चरन्तं लक्ष्मणं त्वमेव अजनयः। सरोवर परितः वाता अपि धन्या खलु ये मोदेन रामः स्पृश्यन्ति। अद्य एतत् सर्व दृष्ट्वा सर्वे सेवकाः रामस्नेहात् सबाष्पनयनात् चिन्ताकुलाश्च दुःखेन दग्ध शरीराः अयोध्यापौराः मह्यं निर्भाग्यायः गरेयन्ति। गुरुजनैः सह कमपि विमर्शम् अकृत्वा मन्त्रिणां मतानि अविगण्य केवलं भार्यावर परिपूर्णयितुम् अहम् एतावत् महन्तं निर्णयं कृत्वा स्वकुलनाशकौ अभवम्। सुमन्त्र, रे सुमन्त्र, नय मां तत्स्थानम् यत्र मे बहिश्चराः प्राणा इव रामः वर्तते। अयि कौसल्ये, इदानीं मम अन्तःकालः समीपामागतः। सत्यमेव कथितं युवाभ्याम् यत् ललाटस्य विधिलिखितं प्रयुज्यतुं न कः अपि समर्थः। कर्म एव सर्वशक्तिमत्। कृतकर्मफलानि इहैव भोक्तव्यानि। कर्म सर्वान् नमयति खलु। हे राम, वत्स, मया सततं चिन्तितं यत् त्वां राजपदे निभोज्यं प्रजान् नितरां कृतार्थाः कृत्वा सर्वान् अनुजान् पुत्रवत् पालयति इति। त्वम् आदिश्यं वनं प्रस्थातव्यम्। परम् अनेन कैकेय्यां सर्वं परिवर्तितम्। अये कपाटिनी कैकेयी, यं त्वं नितराम् आनन्दः, सः मे रामः अधुना निर्गतवान्। अधुना प्रियं तेस्तु। रामः धर्मपरायणः, मम वत्सः। सत्यपि तस्य महानताया समीपं गन्तुम् असमर्थोऽस्मि। वनगमनार्थम् आदिष्ट रामस्य मुखे गमनवेलायामपि स्मितहास्यं दृष्ट्वा मम प्राणाः कथं न निर्गताः, कथं न निर्गताः। हे रघुकुलनन्दन, न कोऽपि मत् मन्दभाग्यः। हे परमेश्वर, यदि मया जीवने किमपि सदाचरितम् आसीत् तर्हि एतस्मिन् क्षणे एव अहं मृत्युं प्राप्नुयाम्।
एतत् जीवन दुःखं मह्यम् असहायं मत्कृते। अये राम कथा खिन्न हृदय मां समाश्वसयितुम् पितरः आगतः। हे पितरः, अधुना युष्माभिः सह मे वसनं सुनिश्चितम्। हे राम, वैदेही, लक्ष्मण, अहमित पितृसकाशं गच्छामः। राम